श्रीमते रामानुजाय नमः। नमस्सर्वेभ्यः। अहम् अधुना मम कार्यालये अस्मि। बहवः मां पृच्छन्ति कथं संस्कृतभाषोच्चारणं सुधारणीयमिति। सरलं वक्तव्यमिति चेत् अभ्यासेनैव तत् सम्भवति। अभ्यासेन सह भगवदनुग्रहः अपि आवश्यकः। एकम् उदाहरणं पश्यन्तु। अद्य वयं पाणिनेः कथां शृणुमः। पाणिनिः महान् वैयाकरणः। तस्य मनसि अतीव ज्ञानपिपासा आसीत्। सः अनुग्रहार्थं घोरं तपः अकरोत्। तस्य भक्त्याः प्रसन्नः स्वस्य डमरुं चतुर्दशवारम् आवादयत्। माहेश्वरसूत्राणि उत्पादनानि इति। अ इ उं ऋ ऋ ए ओ ऐ औ छाय वरट् लन् ञ म ग न नं झ भं घ ढ ध ज ब ग ड ब ख फ छ ठ थ च ट तौ कपै श ष सर् हल्। एतत् माहेश्वरसूत्राणि अस्माकं व्याकरणस्य आधारभूतानि सन्ति। माहेश्वरसूत्राणि प्रतिदिनम् आवर्तयन्तु, ध्यायन्तु च, तेन संस्कृतभाषाज्ञानं वर्धते इति महान्तः एवं वदन्ति। अन्यः कश्चित् मार्गः अपि अस्ति। किं तत्? प्रतीक्षां कुर्वन्तु।